गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्त्रीरसादनम् श्रीमन्महागणाधिपतये नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ शतमानं भवति शतायुः पुरुषश्चरेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। शतमानं भवति शतमानकं शतमानं भवति शतायुश्चतायुर्भवति शतमानकं शतमानं भवति शतायुः। शतमानमिति शतमानं भवति शतायुश्चतायुर्भवति शतायुः पुरुषः पुरुषश्चतायुर्भवति शतायुः पुरुषः शतायुः पुरुषश्चतायुश्चतायुः पुरुषश्चरेन्द्रियश्चरेन्द्रिय पुरुषश्चतायुश्चतायुः पुरुषश्चरेन्द्रियः। शतायुरिति शता आयुः पुरुषश्चरेन्द्रियश्चरेन्द्रियः पुरुषः पुरुषश्चरेन्द्रिय आयुष्यायुश्चरेन्द्रियः पुरुषः पुरुषश्चरेन्द्रिय आयुषे चरेन्द्रिय आयुष्यायुश्चरेन्द्रियश्चरेन्द्रिय आयुष्येवैवायुश्चरेन्द्रियश्चरेन्द्रिय आयुष्येव चरेन्द्रिय इति शता इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्येवेन्द्रिये एवेन्द्रिय इन्द्रिय एवैवेन्द्रिये प्रतिप्रतीन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिये प्रतिप्रतीन्द्रिय इन्द्रिये प्रतिष्ठति तिष्ठति प्रतीन्द्रिय इन्द्रिये प्रतिष्ठति प्रतिष्ठति तिष्ठति प्रतिष्ठति तिष्ठति तिष्ठति। ॐ अग्निरिव चतुर्भव आदित्या इव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्माजुरायुर्भव आजुरायुर्भव धान्यं धनं पशुं बहुपुत्रलाभकं चतुरं वत्सरं दीर्घमायुः अमोघैरमोघैरगहारिभिः चिरञ्जीव चिरञ्जीव सुखी भव यो वैतां ब्रह्मणो वेदा अमृतेनामृताम्बरीं तस्मै ब्रह्मज ब्रह्मा च आयुष्कीर्तिं मृजाञ्जरोः भागधेयेनैवेनं मणयते ब्राह्मण आरुषेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवेनं देवता विरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविति ब्राह्मणे वदन्तिरस्ता ब्राह्मणेच्छो वेदविच्छोदिवेदिवे नमस्कुर्यान्न श्रीलङ्गेऽर्तये देता एव देवताः प्रीणाति पर्यात्यानन्दराजाय सर्वस्तोमोतिरात्रवत्तममहद्भवति सर्वस्यात्यै सर्वश्चरित्यै सर्वमेव तेनाप्नोति सर्वं यजति। शतमानं भवति शतायुः पुरुषश्चरेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। సో పంతులు గారు బాబునైతే ఆశీర్వచనంతో బ్లెస్ చేశారు. సో మరి ఇప్పుడు కేక్ కటింగ్ సార్ స్టార్ట్ చేద్దామా? సో అవర్ లిటిల్ హీరో దేవాంశ్ నందన్ ఫస్ట్ బర్త్డేకి విచ్చేసిన మీ అందరికీ మరొకసారి ధన్యవాదాలు తెలుపుకుంటున్నామండి.